एकं शिशुमन्दिरम् इति संस्कृतशिशुशाला बेङ्गळूरुनगरे 4 वर्षेभ्यः पूर्वं संस्कृतभारती कार्यकर्तृद्वयेन प्रारब्धा। उद्देशः आसीत् 3 वर्षीयानां शिशूनां कृते मातृभाषापद्धत्या संस्कृतपाठः कन्नडपाठः च। एकम् इति कल्पना त्रयाणां सिद्धान्तानां संयोगः। संस्कृतम् अद्वितीयं संख्या इति। संस्कृत अंशः सर्वासां भाषाणां मूलं कल्पनाशक्तिसङ्केतः, अद्वितीय अंशः क्रियाशक्तिसङ्केतः, संख्या अंशः बुद्धिशक्तिसङ्केतः। पाठ्यक्रमः अस्ति समग्रशिशुशिक्षणं पञ्चकोशात्मकशिक्षणं च। ययोः मूलं तु तैत्तरीय उपनिषदि अस्ति। पञ्चकोशाः सन्ति: अन्नमयकोशः, प्राणमयकोशः, मनोमयकोशः, विज्ञानमयकोशः, आनन्दमयकोशः च। एषः पाठ्यक्रमः शिशोः परिपूर्णवर्धनार्थं सहकरोति। शिशोः सर्वाङ्गीनविकासः सिद्ध्यते यदा सर्वेषां पात्राणां सहभागः भवति। पात्राणि सन्ति शिशुः, पोषकाः, अध्यापिकाः, समाजः, प्रकृतिश्च। अत्र प्रकृतिः इत्युक्ते ऋतुः। उदाहरणार्थं हेमन्तऋतौ शिशुः शैत्यम् अनुभवति, स्वरक्षणार्थं मार्गान् अन्विषति। वायुविहारसमये शिशुः वृक्षस्य पर्णस्य वर्णम् अवलोकते, आकाशस्य रूपं धरति मनसि। समान अंशाः दैनन्दिनकथायां, प्रकृतिपीठे, गीते च भवन्ति। येन कारणेन प्रति अनुभवः सुदृढः, दीर्घकालीयः, सुस्मरणीयः च भवति। अतः एते अंशाः मासिकलयम् अनुसृत्य भवन्ति। एषः लयबद्धशिक्षणविधिः उल्लेखनीयः अंशः अस्ति। आम्रकाले आम्रफलस्य अनुभवः साक्षात् भवतु, न तु केवलं पुस्तके चित्ररूपेण। एकम् इति शिशुमन्दिरे 3 अध्यापिकाः माताजीजनाः सन्ति। ताः संस्कृतं, कन्नडं, प्रकृतिं च पाठयन्ति। क्रीडा, हस्तकलामाध्यमेन करकुशलवर्धनार्थं, गीतं, कथा, चित्रकलामाध्यमेन भावनाशक्तिवर्धनार्थं, लयः, अनुशासनं, पुनरावर्तनं माध्यमेन मेधाशक्तिवर्धनार्थं। शिशोः सम्यक् अवगमनम् इदानीन्तनकाले प्रधान आवश्यकता अस्ति इति गणस्य विचारः। यद्यपि शालागणः संख्यात्मकवर्धनम् अपि इच्छति, तथापि एतादृशानां शिशुशालानां प्रारम्भः प्रतिप्रदेशे, प्रतिमार्गे भवितुं साहाय्यं कर्तुं सिद्धः अस्ति। एकं लक्ष्यं शिशोः सर्वाङ्गीनविकासः गृहं गृहं प्रति संस्कृतद्वारा। धन्यवादः। जयतु संस्कृतं, जयतु भारतम्।